षष्ठोऽध्यायः धूम्रलोचनवधः ध्यानम् ॐ नागाधीश्वरविष्टराम् फणिफणोत्तं चोरु रत्नावली भास्वद्देहलतान् दिवाकरनिभान् नेत्रत्रयोद्भासिताम् मालाकुम्भकपालनीरजकरान् चन्द्रार्धचूडाम् पराम् सर्वज्ञेश्वरभैरवाङ्कनिलयाम् चिन्तये ऋषिरुवाच इत्याकर्ण्यवचो देव्या स दूतोमर्षपूरितः समाचष्टसमागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्य सुररातः सक्रोधः प्राह दैत्यानामधिपन् धूम्रलोचनम् हे धूम्रलोचनाशुत्वम् स्वसैन्यपरिवारितः तामानयबलादुष्टाम् केशाकर्षणविह्वलाम् तत्परित्राणदः कश्चिद्यदिवोत्तिष्ठते परः सहन्तव्यो मरो वापि यक्षो गन्धर्व एव वा ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रम् स दैत्योद्धूम्रलोचनः वृतःषष्ट्यासहस्राणामथुराणाम् धृतञ्ययौ स दृष्ट्वा तान्ततो देवीन् तुहिनाचलसंस्थिताम् जगादोच्चैः प्रयाहीति मूलम् शुम्भनिशुम्भयोः न चेत्प्रीत्याद्य भवति मद्भर्तारमुपैक्ष्यति ततो बलान्न याम्येष केशाकर्षणविह्वलाम् देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवन् ततः किन्ते ते करोम्यहम् ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचनः हूङ्कारेणैव भस्म चकाराम्बिका ततः अथ क्रुद्धम् महासैन्यमसुराणान् तथाम्बिकान् ववर्षसायकैस्तीक्ष्णैस्तथ शक्तिपरश्वधैः